देशस्य विभिन्न भागेषु अतिवृष्टिप्रकोपः ऋतु विभागेन जम्मू कश्मीरोत्तर प्रदेश हिमाचल प्रदेश उत्तराखंड पंजाब हरियाणा राज्यानि समेत्य देशस्य विविध क्षेत्रेभ्यः इतोपि वृष्टिमालक्ष्य संचेतना संघुष्टा। राष्ट्रीय राजधानी क्षेत्रे अद्य विद्यालयेषु अवकाशः उपकल्पितः। राजमार्गेषु यातायातः बाधितः अथ च रेलयात्रा विमानयात्रा अपि प्रभाविते। रक्षामंत्री राजनाथ सिंह मलेशिया यात्रायां मलेशियायां स्वसमकक्षेण मोहम्मद बिन हसन इत्येतेन सह करिष्यति सह द्विपक्षीय वार्तां। तत्र देशयोः मितः विविध रक्षा सहयोगानां दृढीकरण संभावनाः प्रामुख्येण चर्चिष्यन्ते। ततः राजनाथ सिंह मलेशिया देशस्य प्रधानमन्त्रिणं CYB दातो सेरी अनवर बिन इब्राहिम इत्येतम् अपि सम्मेलिष्यति। वाणिज्योद्योग मंत्री पीयूष गोयल अद्य ब्रिटेन देशस्य द्विदिवसीय यात्रायै प्रस्थास्यति। देशयोः मितः चर्चा प्रवर्तमाने मुक्त व्यापार सहमति पत्रे केन्द्रिता भविष्यति। यूरोपीय मुक्त व्यापार संघटनेन सह व्यापारार्थिक सहभागिता विषये विशेषतः चर्चा भविष्यति। विदेश मंत्री डॉक्टर एस जयशंकर अद्य गांधीनगरतः राज्यसभासनार्थं नामांकनं कर्तुं तत्परः। निर्वाचनायोगेन गोवा गुजरात पश्चिम बंगाल राज्यानां दश राज्यसभासनेभ्यः जुलाई मासस्य चतुर्विंशे दिनांके निर्वाचन कार्यक्रमस्य घोषणा कृता अस्ति। कर्णाटकस्य हम्पीनगरे अनुष्ठीयमानस्य G20 इत्येतदन्तर्गतस्य संस्कृति कार्य समूहोपवेशनस्य अद्य द्वितीयं दिनम्। औपचारिकम् उद्घाटनं तावत् अद्य तत्र जातम्। अद्यतने उपवेशने प्रस्तावनाम् अथ मार्गदर्शक सिद्धान्तान् चाश्रित्य विमर्शः जायते। पश्चिम बंगाल राज्ये त्रिस्तरीयं पंचायत निर्वाचनम् उद्दिश्य अद्य पुनः मतदानं जायमानम् अस्ति। तत्र 96-600 केन्द्रेषु मतदानम् अनुष्ठीयमानम्। अवधातव्यमस्ति यत् पश्चिम बंगाले पूर्वत्र पंचायत निर्वाचन क्रमे मतदानम् अनुसृत्य प्रबलतया हिंसा प्रकरणानि जातानि आसन्। भारतस्य लक्ष्यसेन द्वारा कैनेडा ओपन बैडमिंटन इत्येतस्याः प्रतियोगितायाः पुरुषैकल वर्गीयः चषकः विजितः। निर्णायके द्वन्द्वे चीनदेशस्य ली शेफिंग इत्येतं सह पराजितवान्। लक्ष्यसेन द्वारा एतस्मिन् वर्षे तावत् प्रथमः चषकः जितः अस्ति। इंग्लैंड दलेन एशेज प्रतियोगितायाः तृतीय निकष द्वन्द्वः जितः अस्ति। एवं पञ्चनिकषान्वितायाः प्रतियोगितायाः तृतीय निकषे प्रथमं विजयं प्राप्य एशेज प्रतियोगितायां इंग्लैंड दलेन स्वस्थितिः कथञ्चित् सम्यक् कृता। अद्य श्रावण मासस्य प्रथमः सोमवासरः अस्ति। देशे शिवमन्दिरेषु भक्तानां सम्मर्दः दरीदृश्यते। हर हर महादेव इति जयघोषं कुर्वन्तः श्रद्धालवः जलाभिषेकं कुर्वन्तः आलक्ष्यन्ते।